श्रीमदानन्दतीर्थभगवत्पदाचार्यगुरुभ्यो नमः। हरिः ओम्। सत्युद्रिक्तविदोषसत्सुखमहाज्ञानैकतानप्रभा सर्वप्राभवशक्तिभोगबलसत्सारात्मदिव्याकृतिं सृष्टिस्थाननिरोधनित्यनियतिज्ञानप्रकाशावृत्ति ध्वान्तामोक्षविमोक्षदं हरिपदं नित्यं सदोपास्महे। प्रथमो हनुमन्नाम, द्वितीयो भीम एव च, पूर्णप्रज्ञतृतीयस्तु भगवत्कारसाधकः। गुरुमखिलगुणघ्नं सद्गुणैकाधिवासं शमदमपरिनिष्टं सत्त्वनिष्ठं वरिष्ठं सकलसुजनशिष्टं नित्यनिर्धूतकष्टं हयमुखपदनिष्ठं मां भजन्तु प्रपन्नाः। भवतु यदनुभावादीडमुकोऽपि वाग्मी, जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः। सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। सोमेश्वराय सितभूतिविकस्वराय प्रियप्रबुद्धगिरिजा हृदिभास्वराय तुङ्गोल्लसद्भवनपालितवंशपल्ले माङ्गल्यहेतुचरिताय नमः शिवाय। मिथ्या सिद्धान्तदुद्गान्तविध्वंसनं चक्षुणः जयतीर्थाख्यतरुणिः वासतां नो हृदम्बरे। तं वन्दे नरसिंहतीर्थनिलयं श्रीव्यासाट्पूजितं ध्यायन्तं मनसा नृसिंहचरणं श्रीपादराजं गुरुम्। अर्थिकल्पितकल्पोऽयं प्रत्यजगजकेसरी व्यासतीर्थगुरोर्भूयादस्मदिष्टार्थसिद्धये। प्रणमत्कामधेनं च भजत्सुरतरोपं श्रीभावबोधकृत्पादचिन्तामणि उपास्महे। वन्दारुकल्पतरवे वादिकैरवभानवे श्रीरामचन्द्रगुरवे नमः कारुण्यसिन्धवे। दुर्वादिध्वान्तरवये वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमो दयाळुवे। वादिरासदोपास्य हयग्रीयपदानुकान् वन्दे वृन्दावनाचार्यान् विश्वप्रियगुरुं मुदा। तुङ्गातिनिवासाय ऋजुत्वप्रतिपादकाः प्रामाण्यबोधिनीकर्ता रघुप्रवीरगुरुं भजे। हयग्रीयपदासक्तान् हंस इन्द्रैरपि देवेन्द्रदेशिकान् वन्दे द्वैततत्त्वार्थसिद्धये। प्रत्यक्षो वत्सरगङ्गा सत्यधर्मसन्निधो विश्वोत्तम गुरून् वन्दे सुशान्त्यादिगुणानमम्। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत्, तेन विघ्नाः प्रणश्यन्ति, सिद्ध्यन्ति च मनोरथाः। स्वस्तस्तोषे सन्मङ्गलानि भवन्तो। सम्यक् श्लोकैकश्रवणपठनमात्रेण वक्तुश्च श्रोतॄणां निखिलकलिकतकल्मषापनोदनपटत्रे धर्मादिक्रातसाधने भूते। श्रीहरिवायि सत्यामतिकथा प्रारम्भे किञ्चित् पूर्वकथानुवादः। हरिः ओम्। ಸಜೀವ ರಾಶಿಗಳ